श्रीवक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शुभकर्णोऽवतु श्रुते हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधौ दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठितो वापि जाग्रतः स्ववतोष्णतः चतुर्थैर्वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपां राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्यत्यत्र संशयः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षां सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदष्टौ द्रव्यं पयोधृतां यं यं कामधिविध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठति भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शुभकर्णोऽवतु श्रुते हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधौ दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठितो वापि जाग्रतः स्ववतोष्णतः चतुर्थैर्वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपां राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्यत्यत्र संशयः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षां सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदष्टौ द्रव्यं पयोधृतां यं यं कामधिविध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठति भुवि मानवः
भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूपकर्णोऽवतु श्रुते। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्थिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधौ दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठितो वापि जाग्रतः स्ववतोष्णतः। चतुर्थैर्वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपां। राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्यत्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षां सदैकाग्र्यः षडङ्गन्यासपूर्वकां। हुत्वा तदन्ते विधिवदष्टौ द्रव्यं पयोधृतां। यं यं कामधिविध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठति भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूपकर्णोऽवतु श्रुते। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्थिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधौ दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठितो वापि जाग्रतः स्ववतोष्णतः। चतुर्थैर्वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपां। राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नास्यत्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षां सदैकाग्र्यः षडङ्गन्यासपूर्वकां। हुत्वा तदन्ते विधिवदष्टौ द्रव्यं पयोधृतां। यं यं कामधिविध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठति भुवि मानवः
भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः।